वामाङ्कस्थितजानकी परिलसत्कोदण्डदण्डं करे चक्रं चोर्ध्वकरेण बाहुयुगले शङ्खं शरं दक्षिणे बिभ्राणां जलजातपत्रनयनं भद्राद्रिमूर्धस्थितं केयूरादिविभूषितं रघुपतिं। सौमित्रियुक्तं भजे श्रीमच्चन्दनचर्चितोन्नतकुचव्यालोलमालाङ्कितां ताटङ्कद्युतिसत्कपोलयुगलां पीताम्बरालङ्कृतां काञ्चीकङ्कणहारनुपुरलस कल्याणदामान्वितां श्रीवामाङ्कगतां सरोरुहकरां सीतामृगाक्षीं भजे द्विभुजं स्वर्णवपुषं पद्मपत्रनिभेषणं धनुर्बाणधरं धीरं रामानुजमहं भजे कौसल्या सुप्रजा रामा पूर्वा सञ्ज्ञा प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ उत्तिष्ठगरुड्वजा उत्तिष्ठ कमला कान्ता त्रैलोक्यं मङ्गलं कुरु वन्दे श्रीरघुनन्दनं जनकजा नेत्रासिताम्भोरुहम् प्रालेयाम्बुमनल्पमञ्जुलगुणं पद्मासनोद्भासिनं चक्राब्जेषु शराशनानि दधितं हस्तारविन्दोतमैः श्रीमन्मारुतिपूजिताङ्घ्रियुगलं भद्राद्रिचिन्तामणिं श्री भक्तलोका कल्पाख्यवल्लरिविनं रजनैकबन्धो कारुण्यपूरपरिपूरितसत्कटाक्षे भद्राद्रिनाथदयिते तव सुप्रभातम् अम्लानभक्तिकुसुमामलिनाप्रदीपाः सौधाञ्जयत्य विरला गुरुधूमराजिः नाकं सृशन्ति धरणि सुरवेदनादाः भद्राद्रिशेखरविभो तव सुप्रभातम् सान्द्रोडुरम्य सुषुमान विभाति राजा दीनो यदा गतवसुर्मलिनान्तरङ्गः दैन्यं गता कुमुदुनी प्रियविप्रयोऽगात् भद्रादृशेखरविभो तव सुप्रभातम् मदितिष्ठति भानुबिम्बम् गाढं प्रीयातिमिरं ककुभप्रसन्नाः त्वत्साङ्गतं खगरुतैः कदयन्ति मद्रौ भद्राद्रिशेखरविभो तव सुप्रभातम् आदित्यलोलकरलाल न जातहर्षा सा पद्मिनी त्यजति मासकृदास्य मुद्राम् चाटुवचा सरोजौ तव सुप्रभातम् प्रालेयबिन्दुनिकरा नवपल्लवेषु बिम्बाधरे स्मितरुचिं तव संवदन्ति आयान्ति चक्रमिथुनानि गृहस्थभावं भद्राद्रिशेखरविभो तव सुप्रभातम् आनेतुमास्य पवनं तव सत्सुगन्धि माल्यानि जाति कुसुमानि सरोरुहाणि आमर्दयं सुरभिगन्धमहोऽभिवाति भद्रादृशेखरविभो तव सुप्रभातम् वेणु निनदेन समं प्रवृत्ताः द्वन्द्वं तिहं समिधुनानि तुषारपक्षान् भद्राद्रिशेखरविभो तव सुप्रभातम् निद्राः कर्षन्ति ते कलितघीकृतिशृङ्खलानि वाहामुखोष्ममलिनीकृतसैन्धवांसाः भद्रादृशेखरविभो तव सुप्रभातम् श्रीवन्दिनस्तव पटन्ति च मञ्जुकण्ठैः मन्द्रं नदन्ति मुरुजा शुभशङ्खनादैः भद्रादृशेखरविभो तव सुप्रभातम् ेतनरधारवयो महेशाः शुद्धोक्षवाहनगता वसवोऽपि सिद्धाः द्वारे वसन्ति तमदर्शनलालसास्ते भद्राद्रिशेखरविभो तव सुप्रभातम् चक्राङ्गवाहविधिरेषु सुरेश्वरोऽयं देवर्षिभिर्मुनिगणैः सह लोकपालैः रत्नोपदाञ्जलिभरोऽभिमुखं समास्ते भद्रादृशेखरविभो तव सुप्रभातम् दातुं भवान् विविध गोधनरत्नपूगान् आलोकनाय मुकुरादिसुभार्दपुञ्जान् आदाय देहलितले त्रिदशा निषण्णाः भद्रात्रिशेखरविभो तव सुप्रभातम् गोदावरी विमलवारिसमुद्भवानि निर्हारिपुष्पविसराणि मुदाहरन्तः शुश्रूषया तव बुधाः प्रतिपालयन्ति भद्राद्रिशेखरविभो तव सुप्रभातम् ेलालमङ्गवरकुङ्कुमकेसराज्यैः पुन्नागनागतुलसीवकुलादिपुष्पैः नीता सुतीर्थकलशाभिषेचनाय भद्रादृशेखर विभो तव सुप्रभातम् कस्तूरिकासुरभिचन्दनपद्ममालाः पीताम्बरं च तडिदाभमनल्पमूल्यं सज्जीकृतानि रघुनायकमञ्जुलानि भद्राद्रिशेखरविभो तव सुप्रभातम् केयूरकङ्कणकलापकिरीटदेवा चन्दाङ्गुलीयकमुखानवरत्नभूषाः राजन्ति तावकपुरो रविकान्तिकान्ताः भद्राद्रिशेखरविभो तव सुप्रभातम् गोदावरीसलिलसम्प्लवनिर्मलाङ्गाः दीप्तोर्ध्वपुण्ड्रतुलसीनलिना क्षमालाः श्रीवैष्णवास्तव पठन्ति विबोधगाधाः भद्राद्रिशेखर विभो तव सुप्रभातम् स्वर्लोकवारमनिता सुरलोकतोमी रम्भादयो विमलमङ्गलकुम्भदीपैः सङ्गीभवन्ति भवदङ्गणपूर्वभागे भद्रादृशेखरविभो तव सुप्रभातम् सीताप्रबालसुमनोहरपाणियुग्मा संवाहितात्मपदपङ्कजपद्मनेत्रा सौमित्रिसादरसमर्पितसौम्यसेया भद्राद्रिशेखरविभो तव सुप्रभातं वंशे निशाचरवधाय कृतावतार पादेव्यरेणुहृतगौतमदारशापा भद्रात्रिशेखरविभो तव पाठी न कुव्यावतार भृगुनन्दनराघवेन्द्र तालङ्ककृष्णयवनान्तकबुद्धरूपा भद्राद्रिशेखरविभो तव सुप्रभातम् ब्रह्मादि स्तव पादभक्ता सम्पुल्लतामरसभासुरलोचनाद्यैः आनन्दयश्वरि पुषोदनचापधारिल् भद्रादृशेखरविभो तव सुप्रभातम् तल्पं विहाय कृपया वरभद्रपीठम् आस्ताय पूजनमशेषमिदं गृहीत्वा भक्तान शेषभुवनानि च पालयस्वा भद्राद्रिशेखरविभो तव सुप्रभातं कुन्दसुन्दरदन्तपङ्क्तिविभासमानमुखाम्बुजम् नीलनीरदकाय शोभितजालकीतटदुज्ज्वलम् शङ्खचक्रशराशनेषु विराजमानकराम्बुजं भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् अव्यसम्भव शङ्करादिविरचिताङ्गृपयोरुहम् मेरुनन्दन भद्रतापसमानसाब्ज नम्रभक्तजनेष्टदायक पद्मपीठसमास्ति तौ गौतमीक्षणलालसं रामसुधाकरम् भीतभानुतनुभवार्तिनिवारणातिविशारदम् पादनम्रविभीषणाहितवैरिराजविभूतिकम् भी भी भीमरावण भीमरावणमत्तवारण सिंहमुत्तमविक्रमं भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् घोरसंस्कृति दुस्तराम्बुदि कुम्भसम्भव सन्निभं योगिवृन्दमनोरविन्दसुखेसरोज्ज्वलषट्पदं भक्तलोकविलोचनामृतवर्तिकायितविग्रहौ भद्रभूधरशेखरं प्रणमामि रामसुधाकरं भूसुताचिररोचिषं वरसत्पदैकविहारिणम् तापनाशनदीक्षितं नत चातकावलिरक्षकं चित्रचापकृपाम्बुमण्डलनीलविग्रहभासुरं भद्रभूधरशेखरं प्रणमामि रामपयोधरं प्रणमामि रामपयोधरं प्रणमामि रामपयोधरम् इति भद्राद्रिराम सुप्रभातस्तोत्रं सम्पूर्णम्